श्रीगुरुभ्यो नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। श्रीगुरुभ्यो नमः। हरिः ओम्। नमोऽस्तु रामाय सलक्ष्मणाय देवै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्तापयामास दिदर्क्षुर्जनकात्मजां ततो गृद्धस्य वचनात् सम्पातेर्हनुमान् बली शतयोजन विस्तीर्णं पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गतां निवेदयित्वा भीज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रीसुतानपि शशुरमक्षं च निष्पिष्य ग्रहणं समुपागमत्। धन्यवादः महोदय। समाप्तम्। महान् सन्तोषः। अहम् इदानीं शेर् करोमि। अस्तु, वयम् आरम्भं कुर्मः। रघुवंशे द्वितीयसर्गे वयं स्मः। यावत्पर्यन्तं किं जातम् इत्युक्ते, दिलीपः नन्दिन्याः धेनोः सेवां करोति। एकस्मिन् दिने नन्दिनी हिमालये एकां गुहां प्रविष्टवती। तत्र एकः सिंहः तस्याः उपरि आक्रमणं कृतवान्। दिलीपः तं सिंहं मारयितुं प्रयत्नं कृतवान्, किन्तु तस्य हस्तः स्तब्धः जातः। सः किमपि कर्तुं न शक्तवान्। तदा सिंहः मनुष्यवाचा उक्तवान्, अहं सामान्य सिंहः न, अहं किङ्करः, शिवेन नियुक्तः। अत्र विद्यमान देवदारु वृक्षस्य रक्षणार्थम् अहं शिवेन पार्वत्या च नियुक्तः अस्मि। यः कोऽपि मृगः अथवा प्राणी अस्य वृक्षस्य प्राङ्गणे आगच्छति चेत् अहं तं मारयित्वा खादामि। अहं मृगाय अन्यत्र न गच्छामि। इदानीं एषा धेनुः अत्र मम अङ्कणे प्रविष्टवती, अतः अहं तं मारयित्वा खादामि। अद्य मम भोजनम् एषा इति सिंहः उक्तवान्। वार्तालापः प्रचलति। अनन्तरं दिलीपः उक्तवान्, एक बार्टर् एक्स्चेञ्ज्, मम शरीरं खादतु, धेनुं त्यजतु इति प्रार्थितवान्। सिंहः अङ्गीकृतवान्। अत्र श्लोकस्य आरम्भः भवति। अहं श्लोकं पठामि।
तथेति गामुक्तवते दिलीप सद्य प्रतिष्ठम्ब विमुक्त बाहुः सन्यस्त शस्त्रो हरये स्वदेहम् उपानयत् पिण्डमिवामिषस्य। पद विच्छेदं कुर्मः। तथा इति गाम् उक्तवते दिलीपः सद्यः प्रतिष्ठम्ब विमुक्त बाहुः सः न्यस्तशस्त्रः हरये स्वदेहम् उपानयत् पिण्डम् इव आमिषस्य। अत्र तथा इति तथेति अत्र गुणसन्धि अस्ति। गामुक्त दिलीपः सद्यः, दिलीपः सद्यः, दिलीपः विसर्गः सन्धि अस्ति अत्र, किन्तु उच्चारणं अग्रे गच्छति चेत् विसर्गस्य स्थाने सकारः श्रूयते, दिलीपः सद्यः इति श्रूयते। अनन्तरं सद्य प्रतिष्ठ, अत्र यद्यपि विसर्गः तत्र तस्य उच्चारणम् उपध्मानीयः। सः न्यस्तः, सः अत्र विसर्गस्य लोपः। शस्त्रो हरये, न्यस्तशस्त्रः हरये, अत्र विसर्गस्य उकारादेशः। अनन्तरम् अकार उकारयोः गुणप्राप्ति। स्वदेहम् उपानयत् पिण्डम्, पिण्डम् इव आमिषस्य, अत्र सवर्ण दीर्घसन्धि अस्ति। अकार आकारयोः सवर्ण दीर्घसन्धि अस्ति। अस्तु, अत्र श्लोकस्य सामान्य अर्थं पश्यामः चेत् तथास्तु इति वदति, सिंहः वदति। पूर्वं सः किं कृतवान्? दिलीपः उक्तवान् मम शरीरं खादतु तेनुं त्यजतु इति। सिंहः अङ्गीकृतवान्। यथा भवान् कथयति तथा एव भवतु, तथास्तु इति सिंहः उक्तवान्। सिंहः दिलीपस्य प्रार्थनां स्वीकृतवान्। तत्क्षणे एव दिलीपस्य स्तम्भितः भुजः विमुक्तः जातः। दिलीपः स्वस्य आयुधं त्यक्तवान्। अनन्तरं राजा दिलीपः सिंहाय खादितुं स्वशरीरं मांसपिण्डमिव विनयेन समर्पितवान्। वयम् अत्र पुस्तके एतदपि दत्तमस्ति, अन्वयः। अनन्तरं प्रतिपदार्थविषये किञ्चित् पश्यामः। तथा, तथास्तु एव, तथा भवतु, तथा इति गामुक्तवते हरये सद्यः प्रतिष्ठम्ब विमुक्त बाहुः सः दिलीपः न्यस्तशस्त्रः सन् स्वदेहम् आमिषस्य पिण्डमिव उपानयत्। आमिषम् इत्युक्ते मांसं, स्वदेहं मांसपिण्डमिव सः समर्पितवान्। उपानयत् इत्युक्ते उपनयनं, समीपे नयति उपनयनम्, अथवा उपानयम् इत्युक्ते गिफ्ट्, अतः समर्पितवान् इति अर्थे। स्वस्य शरीरं सः समर्पितवान्। अनन्तरं किं जातं? यदा सिंहः तथास्तु इति उक्तवान्, तत्क्षणे एव दिलीपस्य स्तम्भितः हस्तः इदानीं विमुक्तः जातः, फ्री अभवत् तस्य हस्तः। तेन कारणेन सः किं कृतवान्? तस्य आयुधानि बहिः स्थापितवान्, भूमौ स्थापितवान्। तथा, तथा इत्युक्ते तत्र तेन प्रकारेण यथा भवान् कथयति तथा एव भवतु इति भावः। तथा गाम्, गाम् अत्र गो शब्दः एव गाम्,
को शब्दः अत्र ऋषभः इति अर्थे भवति, धेनुः इति अर्थे भवति, अनन्तरं वाणी वाक् इति अर्थे अपि भवति। अत्र वाक् अर्थे अत्र प्रयुक्तः अस्ति पदं गाम्, द्वितीयविभक्ति एकवचनं वाचम् इति अर्थे भवति। तद् वाणीं वचनम् उक्तवते कथितवते सति उक्तवते तद् उक्तवत् प्रातिपदिकम् इक्तवतु वच् प्लस् इक्तवतु उक्तवत् भवति, अनन्तरम् उक्तवते कृदन्तशब्दः चतुर्थी। सद्यः तत्क्षणे सपदि, प्रतिष्ठम्बात् प्रतिबन्धात्, विमुक्तः त्यक्तः मुञ्चितः, बाहुः भुजः हस्तः, प्रतिष्ठम्ब विमुक्त बाहुः शब्दं भुजं पुनः चालयितुं शक्तः दिलीपस्य विषये वदति। न्यस्तं न्यस्त सन्न्यस्त सन्यासी इति वदामः, त्यक्तवान् इति अर्थे, आयुधानि त्यक्तवान्, शस्त्रम् आयुधं, न्यस्तशस्त्रः विसृष्टायुधः, दिलीपः स्वस्य आयुधं विसृज्यति इति अर्थः। हरये सिंहाय, हरिशब्दः तस्य विष्णुः इति अर्थे भवति, हरिशब्दः सिंह इति अर्थे भवति, कपिः इति अर्थे भवति, नानार्थकः शब्दः हरि। अत्र सिंह इति अर्थे स्वदेहं स्वस्य देहं स्वस्य शरीरम् उपानयत् समर्पितवान्। पिण्डं पिण्डम् इत्युक्ते पिण्ड अत्र गृहे श्राद्धादि कर्म भवति तदा पिण्डं समर्पयामः। पिण्डम् इत्युक्ते एक कवलम् अथवा भोजनं, लैफ्लेस् थिङ्ग् पिण्डम्। आमिषं मांसं, स्वस्य शरीरं सः मांसमिव निरहङ्कारः सः दिलीपः समर्पितवान् सिंहाय। अत्र पुस्तके दत्तं तात्पर्यं पठामः। दिलीपस्य वचनं श्रुत्वा सिंहः तथास्तु इति अकथयत्। तत्क्षणे एव दिलीपस्य बाहुबन्धः शिथिलः अभवत्। शिथिलः अभवत् इत्युक्ते अत्र मुञ्चितः अभवत्। दिलीपः स्वकीयं शस्त्रम् अधः स्थापयित्वा स्वस्य शरीरं सिंहाय समर्पितवान्। समर्पणसमये सः शरीरं केवलं मांसपिण्डम् इति विचिन्त्य निर्ममबुद्ध्या अर्पणं कृतवान्। अत्र किमपि सन्देहः अस्ति वा? किमपि एक पदस्य विषये, पदस्य अर्थविषये सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु। वयम् अग्रे अपि एकैक पदस्य पदविश्लेषणं कुर्मः, अनन्तरम् अन्वयरचनामपि कुर्मः। तथा इति गाम् उक्तवते, गाम् इत्युक्ते वचनं तथा तथास्तु इति सिंहः उक्तवान्। दिलीपः सद्यः तत्क्षणे एव प्रतिष्ठम्ब विमुक्त बाहुः जातः। तस्य स्तम्भितः बाहुः इदानीं फ्री अभवत्। सः किं कृतवान्? आयुधानि, स्वस्य आयुधानि भूमौ स्थापितवान्, न्यस्तशस्त्रः अभवन्। सः हरये सिंहाय स्वदेहं समर्पितवान्, उपानयत्। कथं समर्पितवान्? एक मांसपिण्डमिव समर्पितवान्। धेनुं त्यजतु मां खादतु इति। किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अन्वयरचनां कुर्मः। उपानयत्,
उपानयति इत्युक्ते अत्र समर्पितवान् इति अर्थे। उप नयत् नयति अनयत् लङ् उप समीपे उपनयत् अत्र उप अनयत् सवर्णदीर्घ उपानयत् इति भवति। अत्र समर्पितवान् इति भावे। कः उपानयत्? सः दिलीपः उपानयत्। कीदृशः सः? न्यस्तशस्त्रः सः। शस्त्राणि सः भूमौ स्थापितवान्। पुनः कीदृशः? प्रतिष्ठम्भ विमुक्तबाहुः। प्रतिष्ठम्भ विमुक्तबाहुः न्यस्तशस्त्रः सः दिलीपः समर्पितवान्। कदा प्रतिष्ठम्भ विमुक्तबाहुः अभवत्? सद्यः, तत्क्षणे एव। कम् उपानयत्? स्वदेहम् उपानयत्। किमिव उपानयत्? पिण्डमिव उपानयत्। कस्य पिण्डम्? आमिषस्य पिण्डम्। आमिषम् इत्युक्ते मांसम्। कस्मै उपानयत्? हरये उपानयत्। हरये मांसपिण्डमिव स्वदेहं सः दिलीपः समर्पितवान्। कीदृशाय हरये? उक्तवते हरये, उक्तवते सिंहाय। काम् उक्तवते? गाम् उक्तवते, वचनम् उक्तवते सिंहाय दिलीपः स्वदेहं समर्पितवान्। कीदृशीं गां? तथा इति गां, तथास्तु तथा इति गाम् उक्तवते सिंहाय दिलीपः स्वदेहं पिण्डमिव समर्पितवान्। सः दिलीपः इदानीं न्यस्तशस्त्रः अनन्तरं प्रतिष्ठम्भ विमुक्तबाहुः। अत्र किमपि सन्देहः अस्ति वा? किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयं पदविश्लेषणं कुर्मः एकैकपदस्य विषये। अव्ययम्, अत्र प्रथमपदं तथा, तथा इति अव्ययम्। अनन्तरम् इति अपि अव्ययम्। गाम्, गोशब्दः, ओकारान्त गोशब्दः स्त्रीलिङ्गः, द्वितीयविभक्ति एकवचनं। गोशब्दः पुल्लिङ्गे अपि भवति, ऋषभ इति। गोशब्दः स्त्रीलिङ्गे अपि भवति, धेनु इति अर्थे। गोशब्दः अत्र वाक् इति अर्थे अत्र स्त्रीलिङ्गे भवति, नानार्थकः गोशब्दः। अनन्तरम् उक्तवते, उक्तवत् शब्दः तकारान्तः, उक्तवत् शब्दः पुल्लिङ्गः, चतुर्थी विभक्ति एकवचनं। दिलीपः अकारान्तः पुल्लिङ्गे दिलीप शब्दः प्रथमा विभक्ति एकवचनं। सद्यः, सद्यः अव्ययम्, तत्क्षणे इति अर्थे। प्रतिष्ठम्भ विमुक्तबाहुः, उकारान्तः प्रतिष्ठम्भ विमुक्तबाहु शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनं। कारणम् एतत् पदं, समस्तपदं दिलीपस्य विशेषणम्, अतः पुल्लिङ्गे भवति। अनन्तरं सः, तकारान्तः तत्शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनं। न्यस्तशस्त्रः समस्तपदम्, अकारान्त न्यस्तशस्त्र शब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनं। हरये हरिशब्दः, इकारान्तः हरिशब्दः पुल्लिङ्गः चतुर्थी विभक्ति एकवचनं। स्वदेहं, स्वदेह शब्दः अकारान्तः स्वदेह शब्दः पुल्लिङ्गः द्वितीय विभक्ति एकवचनम्। उपानयत्, उपसर्गः नी धातुः
परस्मैपदी लङ् लङ् रूपं नी धातोः अनयत् भवति अनन्तरम् उप अनयत् उपानयत् पिण्डं पिण्डशब्दः अकारान्तः पिण्डशब्दः नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनम् इव अव्ययम् आमिषस्य आमिषशब्दः अकारान्तः आमिषशब्दः नपुंसकलिङ्गः षष्ठी विभक्ति एकवचनम् अत्र विद्यमान एतत् सर्वं वयं पठितवन्तः वच् उक्तवते वच् धातु उक्तवतु उक्तवत् अनन्तरम् उक्तवते उक्तवान् उक्तवत् एव उक्तवान् भवति पुल्लिङ्गे अस्तु प्रतिष्ठम्भ विमुक्तबाहुः प्रतिष्ठम्भेन विमुक्तः प्रतिष्ठम्भ विमुक्तः तृतीया तत्पुरुषः अथवा प्रतिष्ठम्भात् विमुक्तः प्रतिष्ठम्भ विमुक्तः पंचमी द्वयमपि तृतीया तत्पुरुषः अथवा पंचमी तत्पुरुषः प्रतिष्ठम्भ विमुक्तः बाहुः यस्य सः प्रतिष्ठम्भ विमुक्त बाहुः बहुव्रीहि कारणं प्रतिष्ठम्भ मध्ये एव अथवा बाहु मध्ये एव अर्थः न तिष्ठति अर्थः दिलीपं प्रति गच्छति अतः अत्र बहुव्रीहि पुल्लिङ्गपदम् न्यस्तशस्त्रः न्यस्तं शस्त्रं येन सह न्यस्तशस्त्रः पुनः बहुव्रीहि कारणं दिलीपस्य विशेषणं शस्त्रमध्ये अर्थः न तिष्ठति न्यस्तमध्ये अर्थः न तिष्ठति बहुव्रीहि स्वदेहं स्वस्य देहः स्वदेहः षष्ठी तत्पुरुषः अनन्तरं स्वदेहः तं स्वदेहम् इति भवति तं द्वितीयविभक्ति एकवचनम् इति सूचयितुं तम् इति लिखामः कमा कृत्वा स्वदेहम् इति पदम् अत्र एकः अलङ्कारः अस्ति पूर्णोपमा अत्र उपमेयः स्वदेहः उपमानं मांसपिण्डम् अथवा आमिषस्य पिण्डम् उपमानम् अनन्तरम् इव इति उपमावाचकशब्दः अस्ति अनन्तरम् उपनयनं साधारणधर्मः अतः पूर्णोपमा अत्र वृत्तम् उपजाति उपेन्द्रवज्र इन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र प्रथमपादे अनन्तरं चतुर्थपादे उपेन्द्रवज्र द्वितीय तृतीय पादयोः इन्द्रवज्र मिश्रणम् इति कारणात् उपजाति अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयम् अग्रिमश्लोकं प्रति गच्छामः अग्रिमश्लोकः तस्मिन् क्षणे पालयितु प्रजानाम् उत्पश्यत सिंहनिपातमुग्रम् अवामुखस्योपरि पुष्पवृष्टिः पपात विद्याधर हस्तमुक्ता पुनः पठामि तस्मिन् क्षणे पालयितु प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्कस्योपरि पुष्पवृष्टिः पपात विद्याधर हस्तमुक्ता पदविच्छेदं कुर्मः तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातम् उग्रम् अवाङ्मुखस्य उपरि पुष्पवृष्टिः पपात विद्याधर हस्तमुक्ता अत्र सन्धि पश्यामः चेत् पालयितु प्रजानाम् अत्र विसर्गस्थाने उपद्मानीय श्रूयते अनन्तरम् उत्पश्यतः सिंह विसर्गस्थाने सकारः श्रूयते विसर्गः अपि अनन्तरं विकल्पेन सकारः अपि आदेशः भवति उत्पश्यतः सिंहनिपात
मुग्रम् इति गच्छति। अनन्तरम् अवाङ्मुखस्य अत्र अवाक् मुखं सन्धिः अस्ति, अनुनासिकसन्धि, ककारस्थाने ङकारः, अनुनासिक आदेशः। मुखस्य उपरि अकार उकारयोः गुणप्राप्तिः, गुणसन्धिः। पुष्पवृष्टिः पपात, पुनः अत्र विसर्गस्य उपद्मानीय उच्चारणं भवति। विद्याधरः हस्तमुक्ता। अस्तु, सामान्य अर्थः तस्मिन् क्षणे भयङ्करं सिंहपतनम् उत्प्रेक्षमाणस्य अधोमुखस्य राज्ञः दिलीपस्य उपरि विद्याधराणां हस्तैः मुक्ता पुष्पवृष्टिः पतिता। पूर्वस्मिन् श्लोके वयं किं दृष्टवन्तः? दिलीपः स्वस्य शरीरं सिंहाय समर्पितवान्, खादितुं समर्पितवान्। सः किं चिन्तितवान्? सिंहः तस्य आक्रमणं करोति, तद् भयङ्करं भवति, खादति, शरीरं खादति, तस्य मरणं भवति इति एव सः चिन्तितवान्। किन्तु अत्र किं जातं? सिंहः तस्य उपरि आक्रमणं न कृतवान्। सिंहः न कृतवान्। सिंहस्य भीकरम् आक्रमणं न जातं, किन्तु पुष्पवृष्टिः जाता। तस्य उपरि अवाङ्कस्य अधोमुखः आसीत्। पिण्डमिव मुखम् अधोकृत्य सः सिंहाय समर्पितवान् स्वस्य शरीरं, देहं। तस्य उपरि सिंहस्य आक्रमणं न जातं, किन्तु पुष्पवृष्टिः जाता। कैः पुष्पवृष्टिः कृता? किङ्करैः अथवा गन्धर्वैः, विद्याधरः, विद्याधरैः, विद्याधर अनन्तरं यक्षः, ईशः, किङ्करः, ये सर्वे देवयोनयः। देवाः न, मनुष्याः अपि न, देवयोनयः इति वदामः। अस्तु, ते आकाशात् तस्य उपरि पुष्पैः अर्चनं कृतवन्तः, श्लाघितवन्तः इति अर्थे। अन्वयः तस्मिन् क्षणे उग्रं सिंहनिपातम् उत्पश्यतः अवाङ्कस्य प्रजानां पालयितुः उपरि विद्याधरहस्तमुक्ता पुष्पवृष्टिः पपात, अपतत्। पपात, अपतत्, पपात लिट् अपतत्। तस्मिन् क्षणे, तत्क्षणे एव पालयितुः, पालयिता, यः पालयति सः पालयिता, पिता। अत्र पालयिता ऋकारान्तशब्दः। प्रजानां पालयिता, प्रजानां पालयिता इत्युक्ते राजा इति अर्थे। उत्पश्यतः, सः सिंहनिपातम् उग्रम्, उग्रम् इत्युक्ते भीकरं, भयङ्करं सिंहनिपातम् उत्पश्यतः, सः एंटिसिपेट् कुर्वन् आसीत्। तदपि कथम्? अवाङ्कस्य मुखम् अधो कृत्वा सः समर्पितवान् आसीत्। अवाङ्कस्य उपरि किं जातं? पुष्पवृष्टिः जाता। पपात, पुष्पवृष्टिः अभवत्, पुष्पैः अर्चना अभवत्। एतत् सर्वं कथं जातम् इत्युक्ते आकाशे विद्याधराः पुष्पैः अर्चिताः। विद्याधरहस्तैः मुक्त पुष्पाणि
तस्य उपरि पतितानि इति अर्थः। पुष्पवृष्टिः अभवत्, पुष्प अर्चनं जातं, किन्तु सिंहस्य आक्रमणं न जातम् इति एव अस्मिन् श्लोके कविः वर्णयति। अत्र किमपि सन्देहः अस्ति वा? किमपि पदस्य विषये? अवाङ्मुखः इति अधोमुखः इति अर्थः। अवाङ्मुखः पुष्पवृष्टि, कुसुमवृष्टिः, पपात इति अपतत् इति अर्थः। अत्र वयं पुस्तके दत्तं तात्पर्यमपि पठामः। यदा सिंहस्य आक्रमणं निरीक्ष्य राजा दिलीपः अवाङ्मुखः भूत्वा स्थितः आसीत्, तदा तस्य शिरसः उपरि विद्याधराः पुष्पवृष्टिम् अमुञ्चन्। अन्वयरचनां कुर्मः। अत्र क्रियापदं पपात। पपात इति क्रियापदमस्ति। पपात इत्युक्ते अपतत्। का पपात? पुष्पवृष्टिः पपात। कीदृशी पुष्पवृष्टिः? विद्याधर हस्तमुक्ता, विद्याधराणां हस्तैः मुक्ता पुष्पवृष्टिः। कुत्र पपात? उपरि पपात। तस्य उपरि पालयितुः उपरि। कासां पालयितुः? प्रजानां पालयितुः। प्रजानां पालयितुः उपरि पुष्पवृष्टिः पपात। पुनः कस्य? अवाङ्मुखस्य। राजा कथं तत्र आसीत्? अवाङ्मुखः आसीत्। पुनः कीदृशस्य? उत्पश्यतः। उत्पश्यतः सः एक्स्पेक्ट् करोति। किं करोति? आक्रमणम् एक्स्पेक्ट् करोति। तादृशस्य महाराजस्य, राज्ञः उपरि कम् उत्पश्यतः? सिंहनिपातम् उत्पश्यतः। सिंहस्य आक्रमणम् उत्पश्यतः। तदपि आक्रमणं कथं भवति? सिंहस्य आक्रमणं बहु लघु भवति वा? न, तद् उग्रं, भीकरं, भयङ्करं। तदा किं जातं? तत्क्षणे एव, तस्मिन् क्षणे एव पुष्पवृष्टिः जाता इति। ईदृशं वयं प्रश्नं पृष्ट्वा श्लोकस्य अर्थम् अवगन्तुं शक्नुमः। अनन्तरम् अन्वयमपि कर्तुं शक्नुमः। अत्र किमपि सन्देहः अस्ति वा? சந்தேகம் अस्ति चेत् पृच्छतु। கா பப்பாத்தன்னு அது வந்து புஷ்பம் தானே, நபுன்சகலிங்கம் தானே. கா பப்பாத்த வருமா? எப்படி வரும்? பப்பாத்தः இது கிரியாபதம். கிரியாபதம் வந்து அந்த வேர்டு வந்து கான்னா அது அது ஸ்திரீலிங்கமா என்ன? அதுக்குதான் கேக்குறேன். நபுன்சகலிங்கம் தானே பतितம்ன்றது இல்லையா? भवतु, किन्तु अत्र लिङ्गे कुत्र भवति भगिनी? पपात एक क्रियापदं, क्रियापदस्य लिङ्ग भवति वा? சரி, அந்த பப்பாத்தக்கு சூட்டபிளா we have to select a question, no? इदानीं पश्यतु, पुष्पवृष्टिः पपात। पालकः पतति, पालिका पतति। अत्र लिङ्गः कुत्र? पतति तो लिङ्ग फ्री किल? पपात इति अपतत् अर्थे पपात। पपात लिट्, अपतत् लङ्, तावदेव किल भगिनी? She is asking about that question, you know, ka pushpavrishtih strilingam kila. आम्, स्त्रीलिङ्गं भवति चेत् अपि पपात, पुल्लिङ्गं भवति चेत् अपि पपात एव किल? அது கேட்கல. அவ கேக்குறது क्वेश्चन வந்து ஏன் கா ஏன் போடுறோம் அப்படின்னு. சோ கா வந்து புஷ்பவிருஷ்டிஹி ஸ்ரீலிங்கமா இருக்கிறதுனால கா போடுறோம். वेर इज का? ओ का पपात प्रश्नवाक्यं वदति. अवगतवान्। यदा वयं प्रश्ननिर्माणं कुर्मः तदा ईदृशमेव करणीयम्।
अत्र पुल्लिङ्गे भवति चेत् कः पपात, स्त्रीलिङ्गे भवति चेत् का पपात, नपुंसकलिङ्गे भवति चेत् किं पपात। अतः अत्र पुष्पवृष्टिः एक स्त्रीलिङ्गपदम् इति कारणात् का पपात। यदि लिङ्गम् अनुसृत्य एव तदा एव तादृशमेव कस्मै कस्यै इति प्रश्नः प्रष्टव्यः। स्त्रीलिङ्गे भवति चेत् कस्यै, पुल्लिङ्गे भवति चेत् कस्मै, स्त्रीलिङ्गसमये कस्मै इति पृच्छामः वा, न भवति किल। स्पष्टं? प्रश्नं वयं लिङ्गम् अनुसृत्य एव प्रश्ननिर्माणमपि भवति किल। अतः एव लिङ्गज्ञानमपि आवश्यकं। पदविश्लेषणं किमर्थं वयं कुर्मः? अकारान्तक, पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गे सर्वं किमर्थं? यदा श्लोकस्य अर्थ अवगमनम् आवश्यकं चेत् तत्र विद्यमानपदानाम् अर्थज्ञानम् आवश्यकम्, अनन्तरं तेषां लिङ्गज्ञानमपि आवश्यकम्। एतत् सर्वं भवति चेदेव श्लोकस्य अर्थ अवगमनं भवति। कविः किं वर्णयति इति वयम् अवगन्तुं शक्नुमः। अतः तादृशमेव प्रश्नः पृष्टव्यः। अन्ये किमपि सन्देहः अस्ति वा? अस्तु। तस्मिन् क्षणे झटिति इत्यर्थे, तत्क्षणे एव झटिति। पालयितुः, रक्षितुः, रक्षिता, रक्षितृ, तृच् प्रत्ययः। पालयितु तदपि तृच् प्रत्ययः। पाल प्लस् तृच् पालयितृ भवति, तदेव पालयिता भवति, तदेव पालयितुः। षष्ठी एकवचनं। पिता, पितुः, पितृ शब्दः, तादृशं रक्षितुः, रक्षितृ शब्दः, तृच्। प्रजानां पालयितु, प्रजानां पालयितु, पालयितुः षष्ठी इति कारणात् अत्र राज्ञः दिलीपस्य इति भवति। पालयिता भवति चेत् राजा इति वदामः। अत्र पालयितुः षष्ठी एकवचनरूपम्। पाल प्लस् तृच् पालयितृ, तद् प्रातिपदिकं पालयितृ। पालयितृ प्रातिपदिकं प्रथम विभक्ति एकवचने पालयिता भवति। पालयिति शब्दः पालयिता भवति प्रथमा विभक्ति एकवचने। उत्पश्यतः, उत्प्रेक्षमाणस्य, एक्स्पेक्टिंग। उत् प्लस् दृश् धातुः शत्रन्तपदम्। उत्पश्यत् प्रातिपदिकम्। निपात, निपतनम्, अतः पतनम् इति अर्थे निपात। सिंहनिपातं, सिंहस्य पतनम् इत्युक्ते आक्रमणम्। उग्रं, भीकरं, भयङ्करम्। अवाङ्मुखस्य, अधोमुखस्य, अवाङ् शब्दस्य बहु नानार्थकाः। एक दिक्, दिशु विषये अपि अवाक् इति भवति। अत्र अधो इति अर्थे भवति। अवाक् मुखम्, अत्र अवाङ्मुखं सन्धिकारणात् अवाङ्मुखं जातम्। अवाङ्मुखस्य अथवा अवाङ्मुखं, षष्ठी एकवचनम् अवाङ्मुखस्य, अधोमुखस्य। पुष्पवृष्टिः, कुसुमवर्षः, वृष्टिः, पपात, अपतत्। विद्याधरः हस्तमुक्ता, विद्याधराणां हस्तैः विसृष्टा। विद्याधराः पुष्पैः अर्चिताः इति अर्थे भवति। विद्याधरः, गन्धर्वः, यक्षः, अप्सरः, एते सर्वे एकः गणः, भिन्नभिन्नगणाः सन्ति। अनन्तरं किङ्कर अपि देवयोनयः, डिवैन् आरिजिन्। अस्तु, पदविश्लेषणं कुर्मः। तस्मिन् तद् शब्दः, दकारान्तः तद् शब्दः पुल्लिङ्गः, सप्तमी एकवचनं। क्षणे, क्षणशब्दः, अकारान्तः पुल्लिङ्गः, क्षणशब्दः, सप्तमी विभक्ति एकवचनं। पालयितुः, पालयितृ प्रातिपदिकम्। ऋकारान्तः पालयितृ शब्दः पुल्लिङ्गः, षष्ठी विभक्ति एकवचनं। प्रजानां, प्रजा शब्दः, आकारान्तः प्रजा शब्दः स्त्रीलिङ्गः, षष्ठी विभक्ति बहुवचनम्।
उत्पश्यतः उत्पश्यत् प्रातिपदिकं तकारान्तः उत्पश्यत् शब्दः पुल्लिङ्गः षष्ठी विभक्ति एकवचनं सिंहनिपातं सिंहनिपात शब्दः अकारान्तः सिंहनिपात शब्दः पुल्लिङ्गः द्वितीया विभक्ति एकवचनम् उग्रम् उग्र शब्दः अकारान्तः उग्र शब्दः पुल्लिङ्गः द्वितीया विभक्ति एकवचनम् अवाङ्मुखस्य अवाङ्मुख शब्दः अकारान्तः अवाङ्मुख शब्दः पुल्लिङ्गः षष्ठी विभक्ति एकवचनम् उपरि अव्ययम् पुष्पवृष्टिः इकारान्तः पुष्पवृष्टि शब्दः स्त्रीलिङ्गः प्रथमा विभक्ति एकवचनम् पपात पत् धातुः परस्मैपदी लिट् भूतकाल लिट् प्रथम पुरुषे एकवचनं पपात विद्याधर हस्तमुक्ता विद्याधर हस्तमुक्ता शब्दः आकारान्तः स्त्रीलिङ्गः केन कारणेन स्त्रीलिङ्गः इत्युक्ते वृष्टिशब्दस्य पुष्पवृष्टिशब्दस्य विशेषणम् अतः स्त्रीलिङ्गः विद्याधर हस्तमुक्ता शब्दः आकारान्त विद्याधर हस्तमुक्ता शब्दः स्त्रीलिङ्गः प्रथमा विभक्ति एकवचनम् अत्र किमपि सन्देहः अस्ति वा अन्ये किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु अत्र सिंहनिपातम् अनन्तरम् अवाङ्मुखस्य पुष्पवृष्टिः विद्याधर हस्तमुक्ता इति समस्तपदानि सन्ति तेषां विग्रहवाक्यं पश्यामः सिंहनिपातं सिंहस्य निपातः षष्ठी तत्पुरुषः सिंहनिपातः सिंहनिपातः कमातं सिंहनिपातं पुष्पवृष्टिः पुष्पाणां वृष्टिः पुष्पवृष्टिः षष्ठी तत्पुरुषः विद्याधर हस्तमुक्ता विद्याधराणां हस्ताः विद्याधर हस्ताः षष्ठी तत्पुरुषः विद्याधर हस्तेभ्यः मुक्ता अथवा विद्याधर हस्तैः मुक्ता पंचमी तत्पुरुषः अथवा तृतीया तत्पुरुषः द्वयमपि शुद्धं विद्याधर हस्तमुक्ता अनन्तरम् अवाङ्मुखस्य अवाक् मुखं यस्य सः अवाक् एव पदम् अवाङ् इति सन्धिकारणात् अभवत् अवाक् मुखं यस्य सः अवाङ्मुखः अत्र बहुव्रीहि दिलीपं प्रति गच्छति इति कारणात् बहुव्रीहि अवाक् मुखं यस्य सः अनन्तरम् अवाङ्मुखस्य इति अस्ति इति कारणात् अत्र अवाङ्मुखः कमातस्य अवाङ्मुखस्य अत्र विशेष अलङ्कारः नास्ति अलङ्कारः इत्युक्ते अर्थालङ्कारः शब्दालङ्कारः भवति एव अनुप्रासः भवितुमर्हति अत्र वृत्तम् उपजाति इन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र उपेन्द्रवज्र पुनः केन कारणेन इन्द्र केन कारणेन उपेन्द्र पुनः पुनः मया वक्तव्यम् इति न भवन्तः जानन्ति एव अतः प्रथम अनन्तरं द्वितीय पादयोः इन्द्रवज्र वृत्तमस्ति अनन्तरं तृतीय चतुर्थपादयोः उपेन्द्रवज्र वृत्तमस्ति मिश्रणम् इति कारणात् उपजातिः अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयम् अग्रिमश्लोकं स्वीकुर्मः उपजाति सेत् इंद्रवज्र उपेन्द्रवज्र सेम आर्डर should come order can be changed न किमपि आर्डर् गिडर् किमपि मिश्रणम् इति उक्तम् नो आर्डर् एनी मिश्रणम् इफ् पादचतुष्टय मध्ये केवलम् एकपादम् अन्य इन्द्रवज्र वा अथवा उपेन्द्रवज्र वा भवतु तद् पर्याप्तम् धन्यवादः किमपि क्रमः नास्ति अत्र स्पष्टम् अस्ति धन्यवादः अग्रिमश्लोकं पश्यामः
अहं श्लोकं पठामि। उत्तिष्ठ वत्सेत्यमुतायमानं वचो निशम्योत्थितमुक्तितः सन् ददर्श राजा जननीमिव स्वां कामग्रथ प्रस्रविणीं न सिंहम्। पुनः एकवारं पठामि। उत्तिष्ठ वत्सेत्यमृतायमानं वचो निशम्योत्थितमुक्तितः सन् ददर्श राजा जननीमिव स्वां कामग्रथ प्रस्रविणीं न सिंहम्। सन्धि विच्छेदं कुर्मः। उत्तिष्ठ वत्स इति अमृतायमानं वचः निशम्य उत्थितम् उत्थितः सन् ददर्श राजा जननीम् इव स्वां गाम् अग्रतः प्रस्रविणीं न सिंहम्। अत्र गां शब्दः धेनु इति अर्थे प्रयुक्तः। गो शब्दः गां धेनुम् इति अर्थे अत्र प्रयुक्तः। पूर्वस्मिन् श्लोके गाम् इत्युक्ते वाणी इति अर्थे प्रयुक्तः। अत्र सामान्य अत्र सन्धि पश्यामः चेत् वत्स इति अकार इकारयोः गुणप्राप्तिः एकारः गुणसन्धिः अस्ति अत्र। अमृतायमानं वचः अत्र अनुस्वारसन्धिः। निशम्य उत्थित अकार उकारयोः गुणप्राप्तिः ओकारः निशम्योत्थित उत्थितः सन् अत्र विसर्गस्थाने सकारः श्रूयते। यदा वदामः तदा सकारः श्रूयते। उत्थितः सन् सकारः श्रूयते। जननीम् इव अत्र किमपि सन्धि नास्ति। स्वां ग्रामगत स्वाम् अत्र अनुस्वारसन्धिः अस्ति। स्वाम् अग्रत प्रस्रविणीम् अत्र विसर्गस्य उपद्मानीय श्रूयते। सिंहम् अन्य किमपि सन्धिः नास्ति इति अहं चिन्तयामि। अस्तु, अत्र सामान्य अर्थः कः इत्युक्ते हे पुत्र उत्तिष्ठ इति धेनोः अमृतसमानं वाक्यं श्रुत्वा राजा दिलीपः उत्थितः। सः राजा अग्रे तिष्ठन्तीं क्षीरं स्राववतीं धेनुं नन्दिनीं स्वकीयं मातरम् इव अवलोकितवान्, किन्तु तत्र सिंहः न दृष्टवान्। अत्र उत्तिष्ठ वत्स वत्स अत्र सम्बोधनं। हे वत्स, इदानीं धेनुः वदति, नन्दिनी वदति, हे वत्स उत्तिष्ठ। एतत् वचनं दिलीपस्य कृते कीदृशम् आसीत्? अमृतवचनम् आसीत्। केन कारणेन अमृतं? सः मरणम् अपेक्षितः आसीत्। इदानीं मरणं न जातम्। इदानीम् उत्तिष्ठ इति एक वाक्यं शृणोति, तद् अमृतायमानम् आसीत्। अमृतवत् वचनं श्रुतवान्। निशम्य श्रुत्वा वचः वाक्यं निशम्य श्रुत्वा उत्थितः सन् सः उत्थितवान्। अत्र उत्थितं द्विवारम् अस्ति। उत्थितं वचः, उत्पन्नं वचः। कीदृश वचः उत्पन्नं? उत्तिष्ठ वत्स इति शब्दः उत्पन्नं। तद् अमृतायमानम् उत्पन्नं वचः अमृतवत् आसीत्। उत्थितं वचः श्रुत्वा दिलीपः उत्थितः। दिलीपः उत्थितवान्। अनन्तरं सः राजा ददर्श, दृष्टवान्। किं दृष्टवान्? अत्र
गां दृष्टवान्, गाम् इत्युक्ते धेनुं दृष्टवान्। कथं सः धेनुं दृष्टवान्? स्वमाता इव, जननी इव तां धेनुं दृष्टवान्, सिंहं न दृष्टवान्। आश्चर्यम्। पूर्वं सिंहः नन्दिन्याः आक्रमणं कुर्वन् आसीत्, इदानीं सिंहः न दृष्टः, केवलं धेनुं दृष्टवान्। सा धेनुः अपि स्वस्य माता इव आसीत् इति कविः अस्मिन् श्लोके वर्णयति। उत्तिष्ठ वत्स इति अमृतायमानं वचः। वचः इत्युक्ते अत्र वाणीं निशम्य श्रुत्वा उत्थितं वचः। अत्र उत्थितं वचः शब्दस्य विशेषणम्। उत्पन्नं वचः श्रुत्वा सः उत्थितः। उत्थितः सन्, सन् इति बीइङ्ग् इति अर्थे। तत् सन्, अस् धातोः शत्रु प्रत्ययः, अस् प्लस् शत्रु इस् इक्वल् टु सत् भवति। सत् शब्दः प्रातिपदिकं, तद् प्रथमाविभक्ति एकवचनं सन् भवति। पठत् पठन् तादृशं। तदर्श दृष्टवान् राजा जननीमिव मातरमिव, तदपि स्वां मातरं, स्वस्य माता इव, गां धेनुम् अग्रतः, पुरतः, साक्षात् पुरतः प्रस्रविणीं, सा इदानीं प्रीत्या क्षीरं अत्र ऊजिङ्ग् औट् आसीत्। प्रस्रविणीं क्षीरधारा अभवत्। कारणम् अत्र प्रीतिः, वात्सल्यं। न सिंहं न दृष्टवान्, सिंहं न ददर्श। ददर्श अत्र पुनः आनेतव्यं। राजा गां ददर्श, राजा सिंहं न ददर्श। अन्वयः वत्स उत्तिष्ठ इति उत्थितम् अमृतायमानं वचः निशम्य राजा उत्थितः सन् त्वां जननीम् इव प्रस्रविणीं गाम् अग्रतः ददर्श, सिंहं न ददर्श। अत्र प्रतिपदार्थं पश्यामः। उत्थितम् अमृतायमानं वचः, वचः नपुंसकलिङ्गपदम्। उत्थितम् अमृतायमानम्, अतः एव सर्वं नपुंसकलिङ्गे अस्ति। उत्थितम् अमृतायमानं वचः। उत्पन्नं सुधासमानं भाषणम्। अमृतम् इव आचरति इति अमृतायते। अत्र अमृतायते एक क्रियापदं। तद् क्रियापदं कथम् आगतम्? अमृतशब्दात्। अतः नामधातुः। अमृताय इति नामधातुः। अत्र पाणिनि धातुपाठे धातवः सन्ति, प्रैमरी धातवः। तदनन्तरं सेकेण्डरी धातवः। किमपि एक प्रत्ययकारणात् सेकेण्डरी धातवः भवति। तदपि वयं दृष्टवन्तः। निच्, निच् द्वारा एक सेकेण्डरी धातु भवति। अनन्तरं सन् प्रत्यय द्वारा सेकेण्डरी धातु। अनन्तरम् अत्र एक क्यङ् इति एक प्रत्यय द्वारा नामधातु, नामपदतः एक धातु निर्माणम्। मम पुत्रः यदा नवनीतं पश्यति तदा सः कृष्णायते, कृष्णवत् सः आचरति इति अस्ति। कृष्णायते, रामायते, अमृतायते, ये सर्वम् अत्र नामधातु। अतः नामधातु अस्ति अमृताय, परे पुनः शानच्, अमृतायते आत्मनेपदी भवति। सामान्यतया नामधातु आत्मनेपदी मध्ये भवति। कृष्णायते, रामायते, अमृतायते, शानच् अत्र अमृतायमान शब्दः। अमृतायमानं वचः नपुंसकलिङ्ग शब्दं।
तस्य विशेषणम् उत्थितं वचः उत्पन्नं वचः केम् औट् वचः उत्पन्नं वचः राजा दिलीपः न जानाति वचः कुतः आगतः इति सः अधोमुखः आसीत् उत्तिष्ठ इति श्रुतवान् अतः तादृशः उत्पन्नं वचः he heard the words उत्स्था तदपि इक्त उत्थित सा धातुः तदेव तिष्ठ इति आदेशः भवति लट् मध्ये सा धातोः तिष्ठति उत् उपसर्गः उत्थितः उत्थितम् उत्थितः उत्थितम् उत्थिता सर्वं त्रिषु लिङ्गेषु भवति अत्र नपुंसकलिङ्गे इति कारणात् उत्थितं निशम्य श्रुत्वा निशम्ये लेप् निशम्य लेप् निशम्य श्रुत्वा राजा नृपः दिलीपः उत्थितः सन् ऊर्ध्वमुखः सन् उत्तिष्ठवान् अथवा मुखम् उपरि कृतवान् अधोमुखः आसीत् इदानीम् ऊर्ध्वमुखः सन् सन् अस्धातोः शत्रु करोति चेत् शत्रु प्रत्ययं योजयति चेत् अस् प्लस् शत्रु सत् भवति कृदन्त शब्दः सत् एव प्रथमाविभक्ति एकवचने सन् इति भवति बीइङ्ग् इति अर्थे भवति प्रस्रविणीं प्रीत्या प्रवृत्त क्षीरधारां तस्याः नन्दिन्याः अड्डर्थः क्षीरं बहिः आगतं कारणं प्रीति प्रस्रवणं क्षीरम् अस्याः प्लस् इति धातु निनि प्रत्ययः प्रस्रविणी गाम धेनु नंदिनी स्वां जननीमिव स्वमातरमिव अत्र स्वा स्वः स्वा स्वं भवति अत्र स्त्रीलिङ्गे इति कारणात् स्वा स्वां द्वितीयविभक्ति एकवचनं स्वां अग्रतः अव्ययम् अग्रतः पुरतः अग्रतः अत्र एक तसिल् प्रत्ययः सामान्यतया तसिल् प्रत्ययः पञ्चम्यर्थे भवति अत्र एतत् सप्तम्यर्थे भवति साक्षात् पुरतः स्थाने अस्ति इति अर्थे भवति ददर्श दृष्टवान् अपश्यत् किन्तु न सिंहं सिंहं न दृष्टवान् अतः सः चकितः प्रथमम् अनन्तरं सर्वं सन्तुष्टः अमुतायमानं वचः श्रुत्वा सः सन्तुष्टः सर्वं कविः अत्र वदति पुस्तके दत्तं तात्पर्यम् एकवारं पठामि तदनन्तरं वयम् अन्वयरचनां कुर्मः अत्र पुस्तके अत्रापि अन्वयः अस्ति मयापि अन्वयं लिखितवान् अहं पठामि यत् मया लिखितम् अन्वयः वत्स उत्तिष्ठ इति उत्थितम् अमृतायमानं वचः निशम्य राजा उत्थितः सन् त्वां जननीमिव प्रस्रविणीं गाम् अग्रतः ददर्श सिंहं न ददर्श अस्तु अनन्तरं तात्पर्यं पुस्तके दत्तमस्ति तद् एकवारं पठामि तस्मिन् एव क्षणे वत्स उत्तिष्ठ इति वचनं दिलीपः श्रुतवान् तद् वचनम् अमृतमिव आसीत् ततः दिलीपः उत्थितवान् अग्रतो अपश्यत् आश्चर्यं तत्र सिंहः नास्ति दुग्धं श्रावयन्तीं नन्दिनीम् एव राजा अपश्यत् तेन्वाह दर्शनं तस्य स्वमातृदर्शनमिव आसीत् अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु उत्तिष्ठ इति वत्स अमृतायमानं वचः निशम्य श्रुत्वा उत्थितम् उत्थितः उत्थितम् अत्र उत्पन्नम् अत्र उत्थितः उत्थितवान् ददर्श
अपश्यत् राजा जननीमिव स्वां स्वस्य गां धेनुम् अग्रतः पुरतः प्रस्रविणीम् अत्र दारा क्षीरधारा आसीत् तस्याः न सिंहं न दृष्टवान्। अस्तु, इदानीम् अन्वयरचनां कुर्मः। ददर्श क्रियापदं ददर्श अपश्यत्। कः ददर्श? जननीं ಏನಮ್ಮ ಜನನೀಂ ಮತ್ತೆ ಜನನೀಂ ಅರ್ಥ ಏನು? जननी माता। ददर्श अपश्यत्। कः ददर्श? राजा ददर्श। कथं भूतः सन्? उत्थितः सन्। कां ददर्श? गां ददर्श। अत्र पश्यतु, कः ददर्श? राजा इति कारणात् कः ददर्श। अनन्तरं गां ददर्श अतः कां ददर्श। अत्र पुल्लिङ्गपदं स्त्रीलिङ्गपदम् अनुसृत्य वयं प्रश्नम् अपि पृच्छामः। कीदृशीं गां? प्रस्रविणीं गां। कामिव ददर्श? जननीमिव ददर्श। माता इव ददर्श। किं कृत्वा ददर्श? निशम्य ददर्श। किं निशम्य? किं श्रुत्वा? वचः निशम्य। वचः श्रुत्वा राजा गां ददर्श। जननीम् इव गां ददर्श। धेनुं ददर्श। किं निशम्य? वचः निशम्य। कीदृशं वचः? अमृतायमानं वचः, अमृततुल्यं वचः। पुनः कीदृशम्? उत्थितं। किम् इति वचः? उत्तिष्ठ वत्स इति उत्थितम् अमृतायमानं वचः निशम्य राजा गां जननीम् इव ददर्श। कीदृश किमिति वचः? उत्तिष्ठ वत्स इति वचः। कुत्र ददर्श? अग्रतः पुरतः ददर्श। न ददर्श, न अपश्यत्। किं न ददर्श? सिंहं न ददर्श। कः न अपश्यत्? राजा न अपश्यत्। कं न अपश्यत्? सिंहं न अपश्यत्। राजा सिंहं न अपश्यत्, राजा गाम् अपश्यत्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् वयं पदविश्लेषणं कुर्मः। उत्तिष्ठ, उत्तु उपसर्गः, स्था धातुः, लोट् उत्तिष्ठ मध्यमपुरुष एकवचनं। वत्स अत्र सम्बोधनं, वत्स ए वत्स पुल्लिङ्ग अकारान्त पुल्लिङ्ग वत्स शब्दः संबोधन प्रथमा एकवचनम्। इति अव्ययम्। अमृतायमानम्, अमृतायमान शब्दः अकारान्त अमृतायमान शब्दः नपुंसकलिङ्गपदं, द्वितीया विभक्ति एकवचनं। कारणं नपुंसकलिङ्गे किमर्थं? वचः तस्य विशेषणम् इति कारणात् वचः नपुंसकलिङ्गे भवति। अनन्तरं वचः, वचः शब्दः सकारान्तः वचः शब्दः नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनं। नपुंसकलिङ्गे भवति चेत् प्रथमा विभक्ति वा द्वितीया विभक्ति वा समानरूपम् इति कारणात् अत्र तस्य स्थानं दृष्ट्वा एव वयं द्वितीया विभक्ति वा प्रथमा विभक्ति वा इति वक्तुं शक्नुमः। तद् कर्तृपदं वा कर्मपदं वा। कर्मपदं भवति चेत् द्वितीया विभक्ति, कर्तृपदं भवति चेत् प्रथमा विभक्ति, किन्तु रूपं समानं भवति नपुंसकलिङ्गे। अनन्तरं निशम्य, निशम्य निशम् ल्यप् अव्ययं निशम्य। अत्र उत्थितं पदम्, उत्थितशब्दः अकारान्तः उत्थितशब्दः नपुंसकलिङ्ग। कारणम् एतत् पदं वचः पदस्य विशेषणम्, अतः नपुंसकलिङ्गे भवति। अकारान्तः उत्थितशब्दः नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनं। पुनः उत्थितः अस्ति, उत्थितः
उत्थितशब्दः एव शब्दः समानं भवति उत्थितशब्दः अत्र पुल्लिङ्गे भवति कारणं दिलीपस्य विशेषणम् इति कारणात् अकारान्तः पुल्लिङ्गः उत्थितशब्दः प्रथमाविभक्ति एकवचनम् अनन्तरं सन् प्रातिपदिकं सत् तकारान्तः सत् शब्दः पुल्लिङ्गः प्रथमाविभक्ति एकवचनम् सन् इत्युक्ते बीइङ्ग् इति अर्थे भवति अनन्तरं ददर्श यदा ददर्श पपात सर्वं डब्लिङ्ग् भवति चेत् तत्र लिट् इति वयम् अवगन्तुं शक्नुमः भूतकालार्थे एव भवति दृश्य धातोः परस्मैपदी लिट् प्रथमपुरुष एकवचनम् अनन्तरं राजा राजन् शब्दः नकारान्तः राजन् शब्दः पुल्लिङ्गः प्रथमाविभक्ति एकवचनम् अनन्तरं जननीम् ईकारान्तः जननी शब्दः स्त्रीलिङ्गे द्वितीयविभक्ति एकवचनम् इव अव्ययम् स्वाम् स्वा शब्दः आकारान्तः स्वा शब्दः स्त्रीलिङ्गः द्वितीयविभक्ति एकवचनम् गाम् गो शब्दः ओकारान्तः गो शब्दः स्त्रीलिङ्गः द्वितीयविभक्ति एकवचनम् अनन्तरम् अग्रतः अग्रतः एक अव्ययं कारणं तस् प्रत्ययः ग्रामतः पुरतः तादृशम् अग्रतः तस् प्रत्ययः अव्ययम् अग्र प्लस् तस् प्रस्रविणीं पदं प्रस्रविणी शब्दः ईकारान्त प्रस्रविणी शब्दः स्त्रीलिङ्गः द्वितीयविभक्ति एकवचनं न अव्ययं सिंहं सिंह शब्दः अकारान्तः सिंह शब्दः पुल्लिङ्गः द्वितीयविभक्ति एकवचनम् अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु अत्र समस्तपदमेव नास्ति अस्तु किन्तु अत्र अलङ्कारः अस्ति पूर्णोपमा अत्र जननी गौः गौः पश्यति जननी इव अतः जननी उपमानं गौः उपमेयः अनन्तरम् इव उपमावाचकः शब्दः अस्ति अनन्तरं साधारणतया प्रस्रवणं प्रस्रवणं स्रवति क्षीरं स्रवति गोः अपि क्षीरं स्रवति वात्सल्य कारणात् प्रीति कारणात् जनन्याः अपि क्षीरं स्रवति वात्सल्य कारणात् अतः अत्र एक पूर्णोपमा अलङ्कारः अस्ति वृत्तम् उपजातिः इन्द्रवज्र उपेन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र अत्र मिश्रणं भवति चेत् अत्र उपजातिः इन्द्र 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 उपेन्द्र अथवा उपेन्द्र इन्द्र इन्द्र अथवा इन्द्र इन्द्र किमपि काम्बिनेशन् भवतु एक मिश्रणम् इति उक्तं मिक्सिङ्ग् तावदेव कियत् मिक्सिङ्ग् तद् न भवति अत्र उपजातिः क्रमः कति उपेन्द्रवज्र कति इन्द्रवज्र किमपि नास्ति इन्द्रवज्र उपेन्द्रवज्र मिश्रणम् इट् केन् बि इन् एनी मैनर् अत्र उपजातिवृत्तं भवति अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् शान्तिमन्त्रं वदामः अस्तु शान्तिमन्त्रं वदति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः।